नमो नमः। नमः संस्कृताय। सर्वेभ्यः नमो नमः। मित्राणि, भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य। तां कस्याचित् भवनबलभो सुप्तपाराबतायां नीत्वा रात्रिं चिरबलशनात् खिन्नविद्युत्कलत्र दृष्टे सूर्ये पुनरपि भवान् बाहयेदध्वशेषम् मन्दायन्ते न खलु सुहृदा मभ्युपेतार्थकृत्या। तस्मिन् काले नयनसलिलं योषितां खण्डितानां शान्तिनेयं प्रणयविरतो वर्त्मभानोत्यजाशु प्रालेयास्त्रं कमलबदनात् सोऽपि हर्तुं नलिन्या प्रत्याब्रूत त्वयि कररुधिः स्यादनल्पाभ्यसूयः गम्भीराया पयसि सरित चेतसि प्रसन्ने छायात्मापि प्रकृतिषु भगो लक्ष्यते ते प्रवेशम् तस्मादस्या कुमुदविशदा न्यर्हसि त्वं नर्धेयान् मोघीकर्तुं चटुलसफरोद्वर्तनप्रेक्षितानि तस्या किंश्चेत् करधृतमिव प्राप्तवानिरशाखं नीत्वा नीलं सलिलवसनं मुक्तरोधो नितम्बं प्रस्थानं ते कथमपि सखे लम्बमानस्य भावी ज्ञातास्वादो बिभृतजघनां को विहातुं समर्थः।